देवी नमः नित्यो भव ओम खोडियार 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 देवी नमः सर्वगो भव ओम खोडियार देवी नमः सर्वगो भव ओम खोडियार देवी नमः सर्वगो भव ओम खोडियार देवी नमः अविनाशो भव ओम खोडियार देवी नमः अविनाशो भव ओम खोडियार देवी ओम खोडियार देवी नमः अक्लमो भव ओम खोडियार देवी नमः अक्लमो भव ओम खोडियार देवी नमः अक्लमो ओम घोरेभ्यो सघोरेभ्यो घोरघोरधरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते रुद्ररूपेभ्यः ओम घोरेभ्यो सघोरेभ्यो घोरघोरधरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते रुद्ररूपेभ्य ओम धरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते रुद्ररूपेभ्यः ओम घोरेभ्यो सघोरेभ्यो घोरघोरधरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते रुद्ररूपेभ्यः सर्वेभ्यो नमस्ते रुद्ररूपेभ्यः स्वाहा ओम घोरेभ्यो सघोरेभ्यो घोरघोरधरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते रुद्ररूपेभ्यः स्वाहा ओम घोरेभ्यो सघोरेभ्यो घोरघोरधरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते रुद्ररूपेभ्यः स्वाहा नमस्ते रुद्ररूपेभ्यः स्वाहा ओम घोरेभ्यो सघोरेभ्यो घोरघोरधरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते रुद्ररूपेभ्यः स्वाहा ओम घोरेभ्यो सघोरेभ्यो घोरघोरधरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते रुद्ररूपेभ्यः स्वाहा की फिर भी ना को सर्वेभ्यो घोरघोरधरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते रुद्ररूपेभ्यः स्वाहा घोरेभ्यो सघोरेभ्यो घोरघोरधरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते रुद्ररूपेभ्यः स्वाहा घोरेभ्यो सघोरेभ्यो घोरघोरधरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते रुद्ररूपेभ्यः स्वाहा घोरेभ्यो सघोरेभ्यो घोरघोरधरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते रुद्ररूपेभ्यः स्वाहा काम सोलिमंदं हिरण्यं प्राकारं दं जलब्धिं दुग्धं तर्पयन्ते पद्मे स्थिता बल्मवर्णादामे होपवे श्रियं स्वाहा चन्द्रां प्रभसामश्चा ज्वलन्तीं श्रीं लोकदेव दृष्टुदारं तं परिशरणं शरन्ते लक्ष्मी वेदशतां धने स्वाहा आदित्यवर्णतप्रदोदिदातो वनस्पतिस्तव वृक्षस्तव बिल्लवः तस्य फलं गपसार्वतन्तो मायान्तरायाश्च वायालक्ष्मी स्वाहा उपेन्दुमं ददातु मे स्वाहा सुयुक्तपासामलं श्रेष्ठां लक्ष्मीं नाश्याम्यं अभृतिं समृद्धि च सर्वाणि नोग्नैग्रात् स्वाहा गन्धद्वारं दुराधरिषां नित्यपुष्टां गणेशनेश्वरी सर्वभूतानां दामेहोपवे श्रियां स्वाहा मनसः काममाकृति वात सत्यमसि महि पशूनां लोकमन्यस्य महे श्री श्रेयदायशः स्वाहा कर्दमे नम्रता भूता महि सम्भव कर्दमा श्रियं वासय मे कुले मातरं पद्ममा स्वाहा पशुदन्तु सिकदानि चिक्लिद्वत् मे गृहे नीच देवी मातरं श्रियवासय मे कुले स्वाहा दला पुष्करणी पुष्टि 27 फेब्रुआरी માં ખોડિયાર જયંતિ અને અમારે માં ખોડિયારનો બર્થડે હોય ખોડિયારનો જન્મદિવસ હોય તો ખરેખર સાક્ષાત ખોડિયારને યાદ કરતા રવાતું હોય ને કહેવું પડે हे कुलदेवी तू कुळनो दीवो दलनो से धबका शेटू से मंदिर तारू